श्रीमात्रे नमः नवदुर्गास्तोत्रं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् वृषारुढां शूलधरां शैलपुत्रीं यशस्विनीं ददानाकरपद्माभ्याम् अक्षमालाकमण्डलः देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादं तलुते मह्यं चन्द्रघण्टेति विश्रुता सुरासम्पूर्णकलशं रुधिराप्लुतमेव च धनाहस्तपद्माभ्याम् कूष्माण्डा शुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना त्यायनी शुभं धद्या देवि दानवघातिनी ये कवेणी जपाकर्णपूरा नग्ना करास्तिता लम्भोऽस्ति कर्णिकाकर्णितैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोहलता कण्टकभूषणा वरमूर्धध्वजा कृष्णा कालरात्री भयङ्करी श्वेते वृषे समारूढा श्वेताम्भरधरः शुचिः महागौरी शुभं दद्यात् महादेवप्रमोददा सिद्धगन्धर्वयक्षध्यैरसुरैरमरैरपि सेव्यमाना सदा भूयत् सिद्धिदासिद्धिदायिनी इति नवदुर्गास्तोत्रं सम्पूर्णम्